सभृन्नन्दकी चक्री साङ्गधन्वादराधरः तदाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ॐ नमः इति वनमाली गदी साङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी साङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी साङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् यैदं शृणुया नित्यं यच्छापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सौमुद्रेण च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् ऐश्वर्यधनसमुद्रस्य शूद्रस्वमवाप्नुयात् धर्मात्